शिवोहम चिदानन्दरूपः शिवोहम चिदानन्दरूपः शिवोहम शिवोहम चिदानन्दरूपः through the entire Nirvana Shatkam. Shankar continues to disidentify himself with all that belongs to the known, the realm of the body, the realm of the breath, the sheaths, relations, duality, etc. And at the end of each stanza, Shankar categorically declares that his very form is bliss, Shivoham, the eternal, beyond all forms and all that is known. Chidananda-rupah Shivoham-Shivoham Chidananda-rupah Shivoham-Shivoham Mano-Bhuti-Ankara Chittani-Naha मनोबुद्ध्यंकार चित्तानि नाहं न च श्रोत्र जिह्वे न च घ्राण नेत्रे न च श्रोत्र जिह्वे न च घ्राण नेत्रे न च व्योम भूमिर् न तेजो न वायु न च व्योम भूमिर्न तेजो न वायु चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चकोशः न वा सप्तधातुर्न वा पञ्चकोशः न वा पाणिपादम् न चोपस्तपायु न वाक् पाणिपादम् न चोपस्तपायु चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न मे द्वेषरागो न मे लोभमोहो न मे द्वेषरागो न मे लोभमोहो मनो नैव मे नैव मत्सर्यभावः मनो नैव मे नैव मत्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यं न पापम् न सौख्यं न दुःखं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेद न यज्ञं न मन्त्रो न तीर्थं न वेद न यज्ञं
अहम भोजनम नैव भोज्यम न भूतः अहम भोजनम नैव भोज्यम न भूतः चिदानन्द रूपः शिवोऽहम् शिवोऽहम् चिदानन्द रूपः शिवोऽहम् शिवोऽहम् न मृत्योर्न शङ्का न मे जाति भेदा न मृत्योर्न शङ्का न मे जाति भेदा पिता नैव मे नैव माता न जन्म पिता नैव मे नैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यः न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहम् शिवोऽहम् चिदानन्दरूपः शिवोऽहम् शिवोऽहम् अहम् निर्विकल्पो निराकाररूपः अहम् निर्विकल्पो निराकाररूपः विमुक्तवाच्य सर्वत्र सर्वेन्द्रियाणाम् विमुक्तवाच्य सर्वत्र सर्वेन्द्रियाणाम् न च सङ्गतं नैव मुक्तिर्नमेव न च सङ्गतं नैव मुक्तिर्नमेव चिदानन्दरूपः शिवोऽहम् शिवोऽहम् चिदानन्दरूपः शिवोऽहम् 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 चिदानन्दरूपः शिवोऽहम् शिवोऽहम्।